नमो नमः। अजय्यं भारतम् इति वार्तावाहिन्यां समेषां स्वागतं। वन्दे मातरम्। अद्य अधुना मया पठ्यमानम् एकं पुस्तकं, तत् पठनावसरे मम अनुभूतिः इत्यंशे ईषत् संविभज्यते। पुस्तकं तु आङ्ग्लेन विलिखितं वर्तते, किञ्च वेदोक्तिः आनो भद्राः क्रतवो यन्तु विश्वतः। विश्वतः आगम्यमाणाः सर्वेपि उत्तमविचाराः अस्मान् प्रति आयान्तु इति धिया सर्वं पठ्यते। अतः किमिदं पुस्तकं, विषयः कः, लेखकः कः इत्याद्यंशेषु ईषत् आदौ विचार्यते। अत्र इदं पुस्तकं मया पठ्यमानं पुस्तकम् अधुना इण्डिया दट् इस् भारत्। इण्डिया इत्याख्यं भारतम् इत्यर्थः। भाषा यथा मया पूर्वमुक्तम् आङ्ग्लभाषया विलिखितं पुस्तकमिदं। लेखकः श्रीमान् साई दीपकः। प्रचुरणं ब्लूम्स्बर्ग् इति संस्था, प्रचुरणसंस्था इयं। रचनाशैली विषयधारा अर्थात् आङ्ग्लेन जॉनर् इति यदुच्यते तत्तु भारतीयचरित्रं, सभ्यता, संस्कृतिः इति वक्तुं शक्नुमः। लेखकस्य कश्चन लघुपरिचयः आदौ अपेक्षते। अत्र लेखकस्य पुस्तकान्ते लेखकस्य चित्रमपि दत्तं वर्तते, लघुपरिचयोऽपि वर्तते। वृत्त्या अयं वकीलः सर्वोच्चन्यायालये। प्रायः प्रवृत्त्या भारतीयसंस्कृति, सभ्यता इत्याद्यंशेषु अनुरक्तः, संशोधनं लेखनं च करोति इति भाति। भारतीयसंविधानविशेषज्ञोऽप्ययं वाक्पटुः, वार्तावाहिनीषु, विविधवादविवादमञ्चेषु प्रसिद्धोऽयं वक्ता। तन्त्रशास्त्रे स्नातकपदवीभागपि, नीतिशास्त्रे अभिरुचिकारणतः तच्छास्त्रमधीत्य अधुना सर्वोच्चन्यायालये अधिवक्तारूपेण कार्यं करोति इति दत्तं वर्तते। अत्र प्रयुक्ता भाषा कीदृशी इति पश्यामश्चेत् प्रौढा इत्येव वच्मि। विशेषतया नीतिशास्त्रपरिभाषा सर्वत्र प्रयुक्ता वर्तते। एतावान् भागः यन्मया पठितः अद्यावधि, तत्रैव मया नैकानि नूतन आङ्ग्लपदानि गृहीतानि, यथा प्रो बोनो, शुल्कं विना स्वयमेव स्वीकृतं वादकार्यं, लीगल् वर्क् फॉर ए क्लाइंट वित् नो इन्कम्। एवञ्च टाइटुलार्, अस्य उच्चारणम् एवमेव क्रियते वा इति न जाने अहं, तथापि शीर्षिकानिमित्तकः व्याजः इत्यर्थः। डिस्प्यूट रिलेटेड टू ए टाइटल। टेक्टोनिक, इम्पीरियलिज्म, आर्ग्यूइंग काउन्सिल् इत्यस्य प्रायः वादविवादपरिषदिति मन्ये। एवं नैकानि नूतनानि मदर्थं पदानि अत्र पुस्तके आगतानि, मया गृहीतानि च। आङ्ग्लभाषायाः परिचयः मम सीमितः, अतः प्रायः प्रौढा भाषा इति अहं मन्ये। म्लेच्छभाषानिपुणाः प्रायः प्रयुक्ता भाषा सरलेति मन्येरन्, न जाने अहं। विषयोपस्थिति वास्तविकतया विषयस्तु अत्यन्तं गभीरः, शुष्कश्च, तथापि पाठकजिज्ञासा प्रवर्धेत तथा पुस्तकं लिखितं लेखकेन। मम तु पठनगतिः अल्पा एव, अधुनापि अहं पठन्ती एव अस्मि। अग्रिमभागः उच्यते पुस्तकत्रयस्य प्रथमभागोऽयम् इति। द्वितीयसङ्कलनस्यापि प्रचुरणम् अद्यैव सञ्जातमिति श्रुतं। तस्य नाम इण्डिया भारत् पाकिस्तान् इति। अधुना पुस्तकप्रतिपाद्यं किमिति विचारयामः। आदौ अन्ते च वेदान्तर्गतश्लोकद्वयं दत्तं वर्तते। आदौ एकः श्लोकः, अन्ते च अपरः श्लोकः इति। तत्र ऋग्वेदस्य दशममण्डलस्थः 85तमः श्लोकः आदौ प्रस्तूयते।
एवञ्च अवसाने तु असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतङ्गमय इति श्लोकः वर्तते। अत्र पुस्तके विषयोपस्थापनायां भागत्रयम्। एकं तावत् औपनिवेशिकवादः अर्थात् उपनिवेशवादस्य भावः इति वक्तुं शक्नुमः। कलोनियालिटी इति आङ्ग्लेन यदुच्यते। द्वितीयस्तावत् सभ्यता सिविलैजेशन्, संविधानं कान्स्टिट्यूशन्। इमानि पारिभाषिकपदानि संस्कृतेपि मदर्थं नूतनान्येव, अतः अनुवादे वा मम अवगमने वा प्रमादाः दोषाः स्युः। एतदर्थं क्षन्तव्याहं परिष्कृतव्या च इति सविनयं प्रार्थये। प्रथमभागे अस्मिन् पुस्तके तावत् को नाम उपनिवेशवादः, तस्य निर्वचनं, तस्यैव तात्कालिकः दीर्घकालिकः परिणामः, विविधसमुदायेषु एवञ्च आहत्य कस्यचन समाजे च कीदृशाः तस्य परिणामः भवेयुः इति निरूपितं वर्तते। यद्यपि नाहं विशेषज्ञा भारतीयचरित्रविषये, तथापि कुतूहलवशात् यन्मया पठितं गृहीतं तत् केवलम् अत्र संविभज्यते। भवतु। प्रथमभागे उपनिवेशवादविषये सुदीर्घा चर्चा प्रचलति। सर्वादौ तु तच्छब्दस्यैव निर्वचनं दीयते लेखकेन। उप अर्थात् समीपे, निवासः इति पदशः अस्य शब्दस्य अर्थः। कस्यचन अन्यदेशस्य समीपे अथवा तत्स्थाने तत्रैव वासं कल्पयित्वा तत्समुदायस्य समाजस्य वा संस्कृतिः सभ्यतादि मौलिकान् अंशान् तत्स्थानीयाः एव त्यजेयुः अथवा धिक्कुर्युः, तथा करणम् उपनिवेशीकरणं, कलोनैसेशन् इत्युच्यते। अस्मद्राष्ट्रे गतकतिपयशताब्देभ्यो प्रवृत्तेयं प्रथा, यत्र अस्माकं जगति सर्वापेक्षया पुरातनसनातनपरम्परायाः सभ्यतायाश्च समूलतो नाशः। अत्र प्रथमोद्देश्यः क्रिस्टोफर् कोलम्बस् इत्यनेन ऐरोपीययात्रिकेन भारतम् आविष्कृतमिति सर्वैः पठितं स्यादेव। किञ्च तदारभ्य ऐरोपीयानाम् आधिपत्यं कथं भारते प्राचलदिति वर्ण्यते पुस्तकस्य प्रथमभागे अथवा प्रथम अध्याये। भारतस्वातन्त्र्यप्राप्त्यै 75 वर्षाणि अतीतानि, तथापि पाश्चात्यानाम् आगमनेनैव भारते पुरोगतिरागता इति चिन्त्यमाणाः अपि बुद्धिजीविनः अद्यावधि भारते सन्ति इति अत्यन्तदुःखदम् इदं वास्तवं। पुस्तकस्य द्वितीयभागे अर्थात् द्वितीय अध्याये भारतीयेषु उपनिवेशवादप्रज्ञा, कोलोनियल् कान्शियस्नेस्, भारतीयपरम्पराविषये अस्माकम् आस्था, अत्र जातिधर्मः, विद्यास्थानानि इत्यादि अंशाः विशदीकृताः। विशेषतया भारतीयानाम् अस्माकं हैन्दवानां समाजेषु विभागाः, ज्ञानं, प्रापञ्चिकी दृष्टिः, वर्ल्ड् व्यू इति यद् उच्यते, इति नैकेषु विषयेषु चर्चा प्रचलति अस्मिन् अध्याये। अन्तिमे तृतीये च भागे भारतीयानां सभ्यता, अस्माकं संविधानसम्बद्धाः विशेषांशाः प्रस्ताविताः। विस्तरभयात् पाठकानां स्वानुभवनिमित्तम् अवशिष्टं त्यज्यते। पुस्तकप्रतिपाद्यविषये एतावन्मात्रम् उक्त्वा, एतादृशस्य ग्रन्थस्य अस्मभ्यो अद्य किमर्थमपेक्षा वर्तते इत्यस्मिन् विषये मम मतिः
एवं वर्तते। अत्र विषयत्रयं। प्रथमस्तावत् अद्यत्वे बहूनि पुस्तकानि प्रतिदिनम् आयान्ति। सुदैवात् अद्यावधि पुस्तकपठन अभ्यासः लोके न सर्वथा नष्टः। किञ्च पुस्तकरचनायाः प्राक् प्रतिपाद्यविषये पूर्वग्रन्थानाम् अन्वेषणम्, अवलोकनम्, अध्ययनञ्च अङ्गुलिमेयाः एव लेखकाः कुर्वन्ति। अस्मिन् पुस्तकान्ते प्रायः 25 अधिकपुटानाम् उल्लेखः, अर्थात् तेषु पुटेषु विविधशिष्टानां दिग्दर्शनग्रन्थानाम् अर्थात् रेफरेन्सस् तेषाम् उल्लेखः दत्तः वर्तते। अनेनैव ज्ञायते यत् अस्य ग्रन्थसंरचनायाः प्राक् कियान् श्रमः लेखकेन कृतः स्यात् इति। वैश्विकपाठकेभ्यो कदाचित् भारतीयेभ्योऽपि एवम् अस्मत् प्राचीनानां संस्कृति, सभ्यता, परम्परादि विषयेषु गभीरं ज्ञानं नास्ति। यथा अनेनैव लेखकेन पुस्तकेऽस्मिन् उच्यते यत् कॉलोनाइज्ड माइंड्स इति, अर्थात् यद्यपि वयं भौतिकतया स्वतन्त्राः तथापि बुद्धौ परतन्त्रता न अस्मान् जहाति। तादृशानाम् एतत् पुस्तकं नेत्रोद्घाटनम् अवश्यं करोति। अन्ते च कति बालाः ये च शालासु पठन्ति एतादृशपुस्तकानि पठितुं समर्थाः सन्नद्धाश्च भवन्ति इति न जानेऽहं। किञ्च इदं तु सत्यं यत् यदि ते पठेयुः तर्हि अवश्यं भविष्यति वयम् अत्यन्तं सुदृढम् आत्मविश्वासेन परिपूर्णं शक्तिमन्तं भारतं द्रष्टुं पारयामः। अधिकाधिकतया बालाः, यूनाः एतत् क्रीत्वा पठन्तु इति परामृश्यते। तेजस्विनावधीतमस्तु।